ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हृदिमन्तोष्टूयमानोऽप्यगुणो विभ्रविजयते तराम् पूर्वार्धे कथितास्तुर्य पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र वयं सर्वादौ नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यत्र पठितवन्तः यत् केषाञ्चन बाध्यबाधकभावार्थमपि शब्दानां पाठः अत्र कृतः वर्तते। यथा जारभरा श्वपचा इत्यादिषु कर्मण्यणपराप्तः तत्र सः अण न भवतु अजैव भवतु, अतः अत्र अनयोः पाठः कृतः। परन्तु श्वपाक इति शब्दः अपि श्रूयते, अतः तदर्थमुक्तं न्यङ्क्वादिषु पाठात् श्वपाकोऽपि यङोच इति श्वपाकोऽपि भवति। यङोच इति गुणवृद्धिनिषेधः इत्युक्तम्। यङोच इति तु भिन्नः विषयः, परन्तु एकं वाक्यम् अत्रैव समाप्तं भवति। इदं न्यङ्क्वादिषु पाठात् श्वपाकोऽपि इति। ततः यङोचिच इति गुणवृद्धिनिषेधः, अतः चेक्रियः नेन्यः लोलुवः। यङोचिच इत्यनेन तत्र अचः लुक् क्रियते, अतः धात्वंशलोपनिमित्ते आर्धातुके परतः गुणवृद्धिः न भवतः इति पङ्क्तेः अस्याः आशयः। ततः चेक्रियः नेन्यः लोलुवः पोपुवः परिमृचः इत्यादीनि रूपाणि साधितानि। ततः वार्तिकं तत्र एकं पठितं। चरिचलिपतिवदीनां वा द्वित्वमच्चाक्चाभ्यासस्य इति वक्तव्यम् इति। तत्र चरिचलि इत्यादीनां द्वित्वं भवति, अपि च अभ्यासस्य आगागमः भवति इत्युक्तं। तत्र उक्तम् आगागमस्य दीर्घत्वसामर्थ्यात् अभ्यासहरस्वः हलादिशेषः च न अत्र भवतः इति। ततः चराचरः चलाचरः पतापतः वदावदः इत्यादीनि उदाहरणानि साधितानि। हनधातोः सन्दर्भे तत्र उक्तं हन्तेर्घत्वञ्च। गतवार्तिके यदुक्तं तत्सर्वमत्र सम्पद्यते। एतेन घत्वम् एकम् अतिरिक्तं क्रियते इति भावः। ततः तत्र घनघनः इति उदाहरणं साधितं। घत्वमभ्यासस्य उत्तरस्य तु अभ्यासाच्च इति कुत्वम् इत्युक्तं। घनाघनः। तदनन्तरं पाटेर्णिलुक्चोक् च दीर्घश्च अभ्यासस्य इति वार्तिकं पठितं। पठधातोः णौ परतः णेः लुक् भवति, अपि च ऊगागमः अभ्यासस्य भवति, अभ्यासस्य दीर्घश्च भवति इत्युक्तम्। ततः तत्र अत्र पाठूपटः इति उदाहरणम् अस्माभिः साधितं। ततः पक्षे अत्र चरः चलः पतः वदः हनः इत्यादयः अपि प्रयोगाः भवन्ति इत्युक्तम्। तदनन्तरं रात्रेः कृतिविभाषा इति पूर्वं विकल्पेन मुं यः पठितः सः अत्र स्मारितः। रात्रिञ्चरः रात्रिचरः इति उदाहरणद्वयं भवति इत्युक्तम्। ततः इगुपधज्ञाप्रीग्रहकः इति अग्रिमं सूत्रम् अस्माभिः पठितम्। इगुपदादिभ्यः कः स्यात्, क इति प्रत्ययः भवति इति अर्थः पठितः। क्षिपः लिखः बुधः कृशः ज्ञः इत्यादीनि उदाहरणानि साधितानि। प्रीणाति इति प्रियः, किरति इति किरः इति च। ततः उक्तं वासरूपविधिना णुल्तृचावपि भवतः इत्युक्तम्। क्षेपकः क्षेप्ता इत्यादीनि च उदाहरणानि तत्र साधितानि। ततः
अग्रे सूत्रं पठितम् आतश्चोपसर्गे उपसर्गे उपपदे आदन्तात् धातोः कप्रत्ययः स्यात् इति सूत्रस्य उदाहरणं दृष्टं। स्याद्विधः संसृ इत्यादि सूत्रेण विहितस्य अथवा प्राप्तस्य णस्य अर्थात् ण इति प्रत्ययस्य अयम् अपवादः भवति इत्यपि तत्र दृष्टं। ततः तत्र सुल्गः प्रज्ञः इत्युदाहरणद्वयं साधितं। ततः अग्रे सूत्रं पठ्यमानं च अस्ति पाघ्राद्माधेर्दृशः। एते पाघ्रा इत्यादयः ये वर्तन्ते एतेभ्यः कर्तरि शप् प्रत्ययः भवति इति सूत्रस्य अस्य अर्थः दृष्टः। ततः पिबतीति पिबः इति एकम् उदाहरणमत्र अस्माभिः साधितम्। अन्यानि उदाहरणानि तु द्रष्टव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन् सुग्ल इति ग्लै धातोः आदेचः इति आत्वे कृते कप्रत्यये आतो लोप इति भावः। प्रज्ञ इति ज्ञाधातोरातो लोपः। पाघ्रा अत्र लुग्विकरणयोर्लुग्विकरणस्य ग्रहणम् इति मत्वाः पिबतीति पिब इति पाधातोः शप् प्रत्यये तस्य शित्वेन सार्वधातुकत्वात् पाघ्राद्मा इति पिबादेशः। सजादन्त इत्युक्तं शप् पररूपम् इति तत्र पिबतीति पिबः इत्यस्य उदाहरणस्य सिद्धिः इत्थम् अत्र अस्माभिः दृष्टा। एतावांश्च विशेषः आहत्य अस्मिन् पाठे प्रवृत्तः अभूत्। अयम् अस्मत्क्रमे तत्र पूर्वकृदन्तप्रकरणस्य तृतीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य चतुर्थः पाठः तत्र आरब्धो भवति। अत्र अग्रे अस्माभिः पठनीयम् अस्ति जिघ्र इति। तत्र पाघ्राद्माधेर्दृशः इत्यत्र द्वितीयः यः धातुः घ्रा इति पठितः तत्सम्बद्धम् इदमुदाहरणं। घ्रागन्धोपादाने इति गन्धग्रहणार्थे अयं धातुः अस्माभिः पूर्वं यः पठितः तद्विषये इदम् एवं खलु कथयति पाघ्रा इति घ्राधातोर्जिघ्रादेशः तावदेव। जिघ्र अर्थात् शप् प्रत्ययस्य अ इति अवशिष्यते। अतः पररूपादिकं कृत्वा जिघ्रतीति जिघ्रः इति सिद्ध्यति इति भावः। धम इति एवं खलु धमाधातोर्धमादेशः केन पाघ्राद्मा इत्यादिनैव धम श इत्यस्य अ अवशिष्यते। वस्तुतः धमाश यदा श इति शित् प्रत्ययः आदौ यदा परतः लप्स्यते तदैव पाघ्रा इत्येतस्य प्रकृते प्रवृत्तिः भविष्यति इति अर्थः। सम्यक्। अतः धमतीति धमः इति रूपं भवति। पाघ्राद्मा धेट् इत्यस्ति खलु धय इति कथयति धेटः शः। धेट् इति शित् अस्ति खलु क्षन्तव्यं टित् अस्ति खलु धे शप् यतः भौवादिकः अयं धातुः धे अयादेशः धय धय पररूपं धयः। अतः प्रकृते धयति इति धयः। धेट् पाने इति भौवादिकः खलु धातुः धयति धयतः धयन्ति इत्यादीनि रूपाणि अस्माभिः पूर्वं पठितानि। अतः धयति इति धयः इति प्रयोगः भवति।
तदेव कथयति। अयादेशः पररूपमिति भावः। अस्तु। धया कन्या इति कथयति अग्रे। मूले अस्ति खलु धया कन्या। तर्हि इदं स्त्रियाम् उदाहरणं प्रदत्तं। व्याख्याता कथयति अत्र धेट धातुः टित् सः अदन्तो न भवति। यस्तु दन्तः धयशब्दः सः न टित् अतोत्तर टिड्ढाण इति न ङीपिति भावः। धेटष्टित्वात् इत्यारभ्य हरदत्तमतम् इति। खलु धेटष्टित्वात् स्तनन्धै इति खशीवङि प्राप्तः। व्याख्याता कथयन्नस्ति धेटष्टित्वात् इति यद् मूले पाठः अस्ति ततः अग्रे यदुक्तं वर्तते तत् हरदत्तीयं मतं भवति। काशिकाग्रन्थस्य प्रसिद्धः व्याख्याता हरदत्तः तस्येदं मतं भवति इति अत्र भावः। एवं खलु। आम्। धेटष्टित्वात् स्तनन्धै इति खशीव ङि प्राप्तः। कथयति व्याख्याता स्तनन्धै इति स्तनशब्दे उपपदे धेट् धातोः नासिकास्तनयोर्धमाधेटोः इति खशीकृते खीति अनव्ययस्य इति मुमि स्तनन्धयशब्दः। एवं खलु। तत्र खशीकृते धेटष्टित्वात् एवं खलु धेटष्टित्वमाश्रित्य यथा टिड्ढाण इति ङीप् तथा धया कन्या इत्यत्रापि ङीप् प्राप्तः। सः ङीप् खशः अन्यत्र नेष्यते इति हरदत्त आह इत्यर्थः। मूले अस्ति खलु खशः अन्यत्र नेष्यते नाम खशः अन्यत्र अयं ङीप् नेष्यते इति हरदत्तः। एवं खलु। वस्तुतस्तु टिड्ढाण इति सूत्रे टिदाद्यवयवाकारस्यैव ग्रहणम् इति भाष्यविरोधात् इदं चिन्त्यम्। एवं खलु। टिदाद्यवयवाकारस्य एव नाम टिदाद्यवयवभूतः अकारः तत्र अपेक्षितः इति भावः। एवं खलु। न च टित्तु अग्रे कथयति न च टित्वसामर्थ्यादेव स्तनन्धै शब्दात् ङीबिति वाच्यं। धया कन्या इत्यत्र ङीप्रसङ्गात् खशः अन्यत्र नेष्यते इत्यत्र प्रमाणाभावात् तस्मात् स्तनन्धै इति अप्रामाणिकमेव। तस्य प्रामाणिकत्वे गौरादिकं कल्प्यं। गौरादिगणे पाठं कृत्वा स्तनन्धै इति साधनीयमिति भावः। ङीषि अपि उदात्तनिवृत्तिस्वरप्राप्त्या स्वरे विशेषाभावात् इति शब्देन्दुशेखरे प्रपञ्चितम्। अस्तु। खशोऽन्यत्र नेष्यते इति हरदत्तेन एवं प्रकारान्तरेण स्तनन्धै धया कन्या इत्यत्र शप्रत्ययः खशः अन्यः विषयः खलु खशभिन्नः विषयः भवति। अतः प्रकृते नेष्यते किं नेष्यते ङीप् नेष्यते इति भावः। अतः अत्र टावेव भवति इति उक्तं परन्तु भाष्यविरोधो भवति इति शेखरादिषु उक्तं वर्तते इति कृत्वा तन्नेदन् युज्यते इत्युक्तं प्रकारेण। नाम गौरादिगणे पाठसामर्थ्यात् प्रकृते ङीप् इत्यादिकं ङीप् साधनीयः क्व स्तनन्धः इत्यत्र। धया कन्या इत्यत्र तु अदन्तलक्षणः टावेव भवतु इत्युक्तं। नाम खशोऽन्यत्र दृश्यते वक्तव्यस्य अपेक्षा नास्ति हरदत्तेन यदुक्तं तदिति भावः। समीचीनं। ततः अग्रे व्याख्याता कथयति दृशः उदाहरति। एवं खलु। अस्मिन् सूत्रे अन्तिमः धातुः दृश् अस्ति खलु पाघ्राद्मः धेट् दृशः शः इत्यत्र उदाहरति। किमुदाहरति? पश्यः इत्युदाहरति। पश्यति इति पश्यः। व्याख्याता कथयति पश्य इति पाघ्रा इति पश्यादेशः। एवं खलु। अतः तदेव पश्य अ श इत्येतस्यापि अ अवशिष्यते पररूपादिकं कृत्वा पश्यः इति रूपं सिद्धं भवति इति भावः। एवं खलु।
ततः आम् अस्मिन् सूत्रे एतावानेव विशेषः अत्र भवति। नैव नैव इतोपि अस्ति विशेषः, अग्रे गच्छति। घ्रस्संज्ञायान्नेति इदं वार्तिकम्। अथवा सिद्धान्तपरकं वचनं। कोऽर्थः? घ्राधातोः संज्ञायां शोनेत्यर्थः इति कथयति व्याख्यातः। घ्राधातोः संज्ञायां गम्यमानायां शप्रत्ययो न भवति इति भावः। एवं खलु? तत्र उदाह्रियते। किम् उदाह्रियते चेत् व्याख्यातः कुत इति इत्यतः व्याघ्रादिभिरिति, नाम संज्ञायां गम्यमानायां घ्राधातोः शप्रत्ययः न भवति। जिघ्रति इति जिघ्रः इति साधितं खलु अस्माभिः। कुतः न भवति कथयति? व्याघ्रादिभिः इति निर्देशात्। एवं खलु? विशेषेण आसमन्तात् जिघ्रति इति व्याघ्रः, अन्यथा व्याजिघ्रः इति भवति स्म इति भावः। कथयति अन्यथा, तदेव कथयन्नस्ति व्याख्यातः, अन्यथा व्याजिघ्रादिभिरिति निर्दिशेदिति भावः। न व्याघ्रादिभिः सामान्या प्रयोगे इति न कथयेत्, व्याजिघ्रादिभिः सामान्या प्रयोगे इति कथयेत्। अपि च व्याघ्रशब्दसिद्धिरपि न स्यात् इति भावः। एवं खलु? इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। साक्षात् अव्यवहितमेव अग्रिमं सूत्रं भवति। व्याख्याता इङ्गितं करोति अनुपसर्गात्। मूले पश्यामश्चेत् अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेजिचेतिसाहिभ्यश्च इति भवति सूत्रम्। प्रकृते सूत्रस्य पदपरिचयमादौ प्राप्नुमः। तत्र प्रथमं पदं भवति अनुपसर्गात् पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः लिम्पविन्दधारिपारिवेद्युदेजिचेतिसाहिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्? तत्र विग्रहः वक्तव्यः। लिम्पश्च विन्दश्च धारिश्च पारिश्च वेदिश्च उदेजिश्च चेतिश्च सातिश्च साहिश्च। लिम्पविन्दधारिपारिवेद्युदेजिचेतिसातिसाहयः, तेभ्यः लिम्पविन्दधारिपारिवेद्युदेजिचेतिसातिसाहिभ्यः। एवं पञ्चमी विभक्तेः बहुवचनान्तमित्युक्तमेव। अन्तिमं च इति अव्ययम् उक्तमेव। पाघ्राद्माधेट् त्रिशः इत्यतः शः इत्यनुवर्तते। व्याख्याता कथयति शः स्यादिति मूले उक्तं खलु। शः स्यात् शेषपूर्णमिदं, नाम प्रकृते लिम्पादयः यधातवः परिगणिताः तत्र उपसर्गः उपपदभूतः न यदि भवति तर्हि एभ्यः शप्रत्ययः भवति इति भावः। एवं खलु? अग्रे उच्यते लिम्पः विन्दः कथयति लिप उपदेः व्याख्यातः लिप उपदेः विद्लुलाभे इति तुदादौ ताभ्यांशः लिप् श विद् श शेमुचादिनामिति नुम्। एवं खलु? अतः तत्र नुम् इति आगमः भवति। सूत्रे तत्र अर्थः स्पष्टः अस्ति। शे प्रत्यये परतः मुचादिनां नुमागमः भवति। एवं खलु? एवमेव प्रकृतेपि शप्रत्ययः परतः अस्ति एव, अतः नुमागमः भवति।
कथयति सूत्रे कृतनुमौ लिम्पविन्दौ निर्दिष्टौ लिम्पविन्द इति नाम नुमागमपूर्वकमत्र निर्देशः कृतः वर्तते इति भावः। कथयति अतस्तौदादिकयोरेव ग्रहणं गणान्तरे विद्यमानस्य ग्रहणं प्रकृते न भवति। अतः प्रकृते तदेव लिम्पति इति लिम्पः लेपनं करोति यः इति भावः। लिप उपदेः इति खलु धातुः। विन्दति इति विन्दः इति प्रयोगः प्राप्तिं करोति यः सः विन्दः इति भावः। शप्रत्यये सति एवम् उदाह्रियते। सम्यक्। ततः अग्रे उदाह्रियते धारयः लिम्पविन्दधारि धारि इत्यस्ति खलु। व्याख्याता कथयति ध्रिङ् धारणे ध्रिङ् अवस्थाने आभ्यां हेतुमण्यन्ताभ्यां शः एवं खलु। अर्थात् धारि श शप् धारि अ नाम शपः अपि अवशिष्यते शस्यापि अवशिष्यते गुणायादेशौ धारे धारय अनयोः पररूपं धारय अधारय एवं खलु। तर्हि धारयते इति धारयः इति प्रयोगः। एवमेव पारयः इत्यस्ति। व्याख्याता प्रूधातोः णिन्ताच्छः अर्थात् पारि ण्यन्ताच्छः नाम ण्यन्तात् शः इति भावः। पारि शप् पारि गुणायादेषु पारय पररूपमपि वक्तव्यं पारय पारयते इति पारयति इति पारयः नाम समर्थः अस्ति शक्नोति इति भावः। अतः प्रूधातोः अर्थः सः अत्र ग्राह्यः। सम्यक्। अग्रे धारिपारि वेदि एवं खलु। वेदनाख्यादिषु अयं धातुः अग्रिमः इति भावः। विद वेदना चेतनाख्याननिवासेषु इत्यपि पाठः दृश्यते खलु। वेदना नाम ज्ञापन इति भावः। अस्तु। कथयति चुरादिणन्ताच्छः शपगुणायादेशौ शप भवति गुणः अयादेशश्च भवति इति भावः। अतः वेदयः वेदि गुणः अयादेश वेदय पररूपं गुण वेदयः वेदयते इति वेदयः। अग्रे किमस्ति सूत्रे उदेजि इति अस्ति। व्याख्याता कथयति उत्पूर्वात् एजधातोः णिन्ताच्छः एज्रिकम्पने कम्पनार्थकः धातुः। अतः उदेजयते इति उदेजि उदेजयते इति उदेजयः इति उदाहरणमस्ति खलु मूले। व्याख्याता कथयति उत्पूर्वात् णिन्ताच्छः शपगुणायादेशौ उदेजयः। सम्यक् नास्ति क्लेशः। अग्रे सूत्रे दृश्यते चेति एवं खलु। तत्र चिति संज्ञाने णिन्ताच्छः इत्यस्ति। छः णिन्ताच्छः नाम णिन्तात् शः इति भावः। शप् गुणायादेशौ एवं खलु। चेति चेते चेतय चेतय पररूपं चेतय चेतयते इति चेतयः। अग्रे कथयति एवं सातयः चेति साति इति अस्ति खलु। तत्र मूले कथयति किं सातिः सुखार्थः सौत्रः हेतुमण्यन्तः। सुखार्थः अयं धातुः वर्तते हेतुमण्यन्तश्च इति भावः। सातयः तर्हि साति शप् साति
गुणायादेशयोः कृतयोः सातयः सातयते इति सातयः इति रूपं भवति। एवं खलु। ततः व्याख्याता अग्रे कथयति सादिति रूपं साधयितुमाह वा स्वरूपन्यायेन। व्याख्याता कथयति वा स्वरूपन्यायेन क्विपि सात् परमात्मा सात्वन्तो भक्ताः। कथयति क्विप् इति कथयति सातयति सुखयति इत्यर्थे क्विप् णिलोपः। क्विप् अयं क्विप् अग्रे पठिष्यते कर्तरि भवति अयमपि क्विप् इति भावः। कुच्च इति अग्रे पठिष्यते पुनः मतुप् तदस्यास्त्यस्मिन् इति मतुप्। एवं खलु। अतः क्विपि सति सात् इत्यपि रूपं भवति णेर्लोपः भवति। व्याख्याता कथयति यद्यपि क्विप् सामान्यविहितः सातेः शप्रत्यस्तु तदपवादः तथापि वासरूपविधिना क्विबपि भवति इत्यर्थः। सात् परमात्मेति एष ह्येवानन्द इति श्रुतेः श्रुतौ तथा प्रयोगः दृश्यते इति भावः। अतः सुखार्थ इत्युक्तं खलु सात् इति सौत्रः धातुः णिन्तः। कथयति तस्य सुखयितृत्वावगमादिति भावः सात्वन्त इति। सात् परमात्मा भजनीयः येषाम् इति मतुप् मादुबधायाश्चितिमस्य वः। सात्वान् सात्वन्तौ सात्वन्तः बहुवचने अस्ति। तसौ मत्वर्थयति भत्वात् पदत्वाभावान् न जस्त्वम्। एवं खलु। अन्तिमः शब्दः दृश्यते सूत्रे साहि साहयश्च इत्युक्तं खलु। साहिभ्यश्च इत्युक्तं खलु। साहि व्याख्याता कथयति साहेः शः शप् नाम प्रकृते शः मर्षणे इति धातुः भवति चौरादिकः तस्माण्णिन्तात् शपि सति शप्रत्यये शपि च सति गुणायादेशयोः कृतयोः तदेव कथयति मूले व्याख्यायां कथयति साहेः शः शप् गुणायादेशौ अर्थात् साहयः साहयते सा इति साहयः इति रूपम् अत्र सिद्धं भवति। एवं खलु। अग्रे सात्वन्तो भक्ताः इति उक्तं खलु। तदनन्तरं शः मर्षणचुरादिति जातं हेतुमण्यो वा सः धातोः हेतुमण्णिचि सति अपि साहयः इति सिद्ध्यति इति भावः। अग्रे अस्ति दलकृत्यम् अनुपसर्गात् किं प्रलिपः। व्याख्याता कथयति इगुपदलक्षणः कः नाम अत्र उपसर्गः अस्ति प्र इति अतः प्रकृतसूत्रे तु अनुपसर्गात् इत्युक्तम् अतः शः न भवति। शः नास्ति चेत् इगुपदलक्षणः कः इगुपदज्ञाप्रीकृः कः इत्यनेन कप्रत्ययः भवति। कप्रत्यये सति तु नुमागमायापि अवसरः नास्ति। अतः प्रलिपः प्रलिम्पति इति प्रलिपः इति रूपं भवति इति भावः। एवं खलु। अग्रे उच्यते वार्तिकम् अस्ति। व्याख्याता कथयति नौ लिम्पेरिति मूले पश्यामश्चेत् नौ लिम्पेर्वाच्यः वार्तिकमिदमिति कथयति। वार्तिकस्य अर्थं कथयन्नस्ति व्याख्याता नि इत्युपसर्गे उपपदे लिम्पेः शो वाच्य इत्यर्थः। कथयति अनुपसर्गात् इत्युक्तेः पूर्वेण अप्राप्तौ पूर्वेण नाम सूत्रेण अप्राप्तौ वचनं। तर्हि किम् उदाह्रियते इति चेत् तत्र निलिम्पादेवाः निउपसर्गपूर्वक तत्र लिप धातोः शप्रत्ययः क्षेमचादिनाम् इत्यनेन नुम् अतः निलिम्पति इति निलिम्पः इति भावः अथवा बहुवचने निलिम्पाः देवाः इति। एवं खलु।
ततः पुनः अत्र वार्तिकान्तरं पठ्यते। व्याख्याता कथयति गोविन्द इति मूले पश्यामश्चेत् तत्र गवादिषु विन्देः संज्ञायाम् गवादिषु सप्तम्यन्तं पदं विन्देः पञ्चम्यन्तं संज्ञायाम् इति सप्तम्यन्तं। कोऽर्थः नाम गवादिषु शब्देषु उपपदभूतेषु सत्सु विन्दधातोः शप्रत्ययः भवति संज्ञार्थे गम्यमाने। एवं खलु। अतः तत्र उदाह्रियते गोविन्दः व्याख्याते गाः नाम गाः काः उपनिषद्वाचः गाः उपनिषद्वाचः सन्ति प्रमाणतया विन्दति इत्यर्थः। गो उपपदे सति प्रकृते विद धातोः शप्रत्ययः भवति क्षेमचादिनाम् इत्यनेन नोमि सति गोविन्द विभक्तिकारे च कृते सति गोविन्दः गोविन्द गोविन्दः इत्यादयः प्रयोगाः अत्र भवन्ति। सम्यक्। अरविन्दम् इत्यस्ति व्याख्याता कथयति चक्रे नाभिनेम्योः अन्तर्जालप्रोतानि काष्ठानि अराणि तत्सदृशानि दलानि विन्दति इत्यर्थः। कर्मण्यणोपवादश्चः। एवं खलु। गोविन्द इत्यत्र तद् अरविन्दम् इत्यत्र अराणि विन्दति इति विग्रहः वस्तुतः। चक्रे नाम चक्रस्य नाभौ तत्र उक्तवान् खलु चक्रे नाभिनेम्योः अन्तराले नाम चक्रे नाभिः अपि च नेमिः अनयोः अन्तराले सति कथयति अन्तरालप्रोतानि काष्ठानि यानि भवन्ति तानि अराणि इत्युच्यन्ते। तत्सदृशानि दलानि विन्दति इत्यर्थः। नाम तत्सदृशानि अराणि नाम अराणि अरणसदृशदलानि दलानि नाम कमलानि विन्दति प्राप्नोति अथवा एवं प्राप्नोति यः सः अरविन्दः तत् अरविन्दम् इति भवति इति भावः। कमलस्य नामान्तरं भवति खलु परन्तु तत्र इत्थं विग्रहः क्रियते। कर्मण्यणोपवादश्चः इति उक्तमेव। अतः इति कश्चन विशेषः प्रकृते भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति व्याख्यायां मूले च ददाति दधात्योरपि भाषा इत्यस्ति। तत्र ददाति दधात्योः इति षष्ठीविभक्तेः द्विवचनं भवति अत्र अस्मिन् पदे विभाषा इति प्रथमान्तं। तत्र ददातिश्च दधातिश्च ददाति दधाति तयोः ददाति दधात्योः इत्थं विगृह्यते। प्रकृते अनुपसर्गालिम्बविन्ददहरिपारिवेद्यते चेति साहिभ्यश्च इत्यस्मात् अनुपसर्गात् इत्यनुवर्तते। परन्तु ददाति दधात्योः इत्यत्र विग्रहः उक्तः एव। व्याख्याता किं कथयन् अस्ति तत् पश्यामः। दाय धाय आभ्यां शोभा स्यात् इति सूत्रस्य अर्थः। दाय अर्थात् डुदाय दाने धाय अर्थात् डुधाय धारणपोषणयोः इति भावः। अनुपसर्गात् दा धातोः धा धातोः च कर्तृविकल्पेन शप् प्रत्ययो भवति इति अर्थः। एवं खलु। उदाह्रिय तत्र मूले किं ददः ददः दाधातोः ददात्योर्विभाषा इत्यनेन शप् प्रत्ययः एवं धातोरपि शप् प्रत्ययः
ततः जुहोत्यादिभ्यः श्लुः इत्यनेन धातोः द्वित्वं भवति। दादा अ, सम्यक्। ततः अभ्यासः ह्रस्वः, ददा अ। ततः व्याख्याता किं कथयति? शः शप् श्लुः श्लौ इति द्वित्वम् आतो लोपः केन? श्नाभ्यस्तयोरातः, एवं खलु? तदर्थं ङित् अपेक्षितं खलु, अतः सार्वधातुकमपि इत्यनेन तत्र श इत्येतस्य अपितः सार्वधातुकस्य ङित्वम् अधिदिश्यते। ततः श्नाभ्यस्तयोरातः इत्यनेन दा इत्यत्र नाम अभ्यासोत्तरखण्डे यः आकारः तस्य लोपे सति दाद् अदाद इति रूपं सिद्धं भवति इति भावः। अतः ददः ददौ ददाः इत्यादीनि रूपाणि भवन्ति। अग्रे कथयति पक्षे वक्ष्यमाणोणः, व्याख्याता स्याद्विधः सुरसंसर्पतीणवसा वह्रिलिः श्लिष इत्यादि वह्रिलिः श्लिः श्वसश्च इत्यादिना वक्ष्यते इति भावः। कः? अणः इति भावः। अनुपसर्गादित्येव, एवं खलु? प्रदः प्रधः इति नाम उपसर्गः यदि भवति तदा तु शप्रत्ययः न भवति इति भावः। शप्रत्ययः यदि न भवति तर्हि निमित्ताभावे श्लवु इत्यनेन द्वित्वमपि न भवति इति भावः। वा न वा? वस्तुतः ददः ददः इत्यत्र तु लुप्तं शपं निमित्तीकृत्य, तस्य जुहोत्यादिभ्यः श्लुः इत्यनेन श्लुः भवति खलु, तं लुप्तं शपं निमित्तीकृत्य लोपः प्रवृत्तः, एवं खलु? सः च शप् आगतः शकारणात्, वा न वा? यतः ददाधातुर्विभाषा इत्यनेन विकल्पेन शप्रत्ययः कृतः, शप्रत्ययपक्षे निमित्ते सति तत्र शप्रत्ययः आगतः, एवं खलु? तत्र इदानीं शप्रत्ययः नास्ति, पक्षे अणप्रत्ययः इति उच्यमानं वर्तते, न वक्ष्यते, अणप्रत्ययः वक्ष्यते। ओहो, अणप्रत्ययः वक्ष्यते, सः तु स्याद्वदः सुरसंसर्पतीः इत्यत्रत्यः विषयः। अधुना किमुच्यते? अनुपसर्गादित्येव इति भावः। सत्यं सत्यं। नाम उपसर्गः यदि नास्ति तदा तु अयं शप्रत्ययः न भवति। तदा किं भवति इति व्याख्याता कथयन्नस्ति। आतश्च उपसर्गे कः? तदा तु कप्रत्ययः एव भवति इति भावः, एवं खलु? किं तत्र साध्यते? प्रदः प्रधः परौसर्गपूर्वात् दा धातुः धा धातुः, आतश्च उपसर्गे इत्यनेन कप्रत्यये सति आतो लोपि लिटि च इत्यनेन आ इत्येतस्य लोपे सति प्रदः प्रधः इति रूपद्वयं भवति इति भावः। अस्तु अस्तु, अत्र एतावानेव विशेषः वर्तते। समीचीनम्। अग्रे व्याख्याता किं कथयन्नस्ति इति पश्यामः। आम्, किमपि न, एतावानेव विशेषः अत्र प्रवृत्तः। इदानीम् अग्रिमं सूत्रम् अत्र अस्माभिः वर्तते द्रष्टव्यम्। कथयति ज्वलिति, मूले पश्यामश्चेत् ज्वलिति कसन्तेभ्योऽणः इत्यस्ति। तत्र आम्, सूत्रे ज्वलिति कसन्तेभ्यः इति प्रथमं पदं पञ्चम्यन्तं भवति। अणः इति तु प्रथमान्तं भवति। तत्र मूले कथयति इति आद्यर्थः, नाम ज्वलिति इत्यत्र ज्वल इति भवति वस्तुतः।
इति यत् प्रयुक्तं वर्तते तद् आद्यार्थे प्रयुक्तं वर्तते। आद्य नाम प्रथमार्थे प्रयुक्तं वर्तते। ज्वल इति ज्वलिति। ज्वल इति अर्थात् आदिः येषां ते ज्वलतयः। कस् अन्ते येषां ते कसन्ताः। ज्वलतयश्च ते कसन्ताश्च ज्वलिति कसन्ताः तेभ्यः ज्वलिति कसन्तेभ्यः एवं विग्रहः अत्र द्रष्टव्यः। पश्यामः व्याख्याता अपि किम् अग्रे कथयन् अस्ति इति। कथयति तथा च ज्वल इति अर्थात् आदिः येषां ते ज्वलतयः ते च कसन्ताश्च इति ज्वलिति कसन्ताः तेभ्यः इति विग्रहः। तदाह ज्वलादिभ्य इति प्रकृते ददादिधातुर्विभाषा इत्यतः विभाषा इत्यनुवर्तते। अनुपसर्गा लिम्पबिन्दधारि पारिवेद्युदेजि चेति साहिभ्यश्च इत्यस्मात् अनुपसर्गा इत्यनुवर्तते। धातोः प्रत्ययः परश्च इत्येते च अत्र लभ्यन्ते। समीचीनम्। मूले सूत्रार्थः द्रष्टव्यः। ज्वलादिभ्यः कसन्तेभ्यः णः स्याद्वा न भवति विकल्पेन। धातुपाठे ज्वल इत्यतः आरभ्य कस इति धातुं यावत् ये धातवः वर्तन्ते तेभ्यः कर्तरि णप्रत्ययो भवति इति भावः। एवं खलु भ्वादिगणे एते भवन्ति। तत्र ज्वलदीप्तौ चलकम्पने जलघातने टलट्वलवैकल्ये ष्ठलस्थाने हलविलेखने णलबन्धने पलगतौ बलप्राणने धान्यावरोधने च पुलमहत्वे कुलसंस्थाने बन्धुषु च शलहुलपत्लुगतौ हुलहिंसावर्णयोश्च क्वथे निष्पाके क्वथे गतौ मथे विलोडने टुवम उद्गिरणे भ्रमुचलने क्षरसञ्चलने शहमर्षणे रमुक्रीडायां शद्लुविषरणगत्यवसादनेषु शद्लुशातने कृश आह्वानरोदने च कुजसम्पर्चनक्रो कौटिल्यप्रतिष्ठम्भविलेखनेषु बुध अवगमे बीजजन्मनि प्रादुर्भावे च कसगतौ इति एते धातवः तत्र पठिताः वर्तन्ते। क्व ज्वल इतः आरभ्य कस इति धातुं यावत् कसगतौ इति धात्वन्ताः ज्वलिति कसन्ताः भवन्ति एते धातवः। सम्यक्। अग्रे कथयति व्याख्याता कथयति ज्वलदीप्तौ इत्यदारभ्य कसदीप्तौ इत्येवमन्तेभ्यः इत्यर्थः। अस्तु वाणः स्यात् विभाषा इत्यनुवर्तते भावः न विभाषा इत्येतस्य अनुवृत्त्या अयमर्थः लभ्यते इति। पक्षे अच् इति कथयति इगुपदेभ्यः कः इत्यपि बोध्यं न यदि एषु केचन इगुपदाः वर्तन्ते धातवः तेभ्यः तु अच् भविष्यति इति भावः। समीचीनम्। ततः किम् अत्र अग्रे उच्यते पश्यामः। उदाहरणानि उच्यमानानि सन्ति। ज्वालः ज्वलः ज्वलति इति ज्वालः इत्यपि भवति णप्रत्ययपक्षे। णप्रत्ययपक्षे उपधा वृद्धिः भविष्यति णिद्रूपे निमित्ते परतः। अतः ज्वलति इति ज्वालः अपि च तत्र अग्रे चेत् अच् प्रत्ययपक्षे ज्वलति इति ज्वलः इत्यपि भवति इति भावः। चलकम्पने इति अपि धातुः अस्ति खलु। अतः उदाहरणं मूले दत्तं चालः चलः चलति इति चालः णप्रत्ययपक्षे चलति इति चलः इति अच् प्रत्ययपक्षे अपि रूपं भवति। अनुपसर्गादित्येव नाम अनुपसर्गात् लिम्पबिन्द इत्यतः अनुपसर्गात् इत्यपि अनुवर्तते। अतः उदु उपसर्गः यदि अस्ति तदा तु अयं णप्रत्ययः न भवति, तदा तु अजेव भवति इति भावः। अतः उज्ज्वलिति इति उज्ज्वलः। समीचीनम्। अत्र वार्तिकं व्याख्याता कथयति उपसङ्ख्यानमिति। मूले पश्यामश्चेत् तनोतेरुपसङ्ख्यानम् इत्युक्तमस्ति।
तत्र तनोतेः इति षष्ठ्यन्तं भवति, उपसङ्ख्यानम् इति प्रथमान्तं भवति। व्याख्याता कथयति णस्येति शेषः नाम णप्रत्ययस्य तनुविस्तारे इति धातोरपि उपसङ्ख्यानं कर्तव्यमिति भावः। कथयति इहानुपसर्गादिति मूले व्याख्याता कथयनस्ति न सम्बध्यते इति मूले पङ्क्तिः पठनीया। इह अनुपसर्गादिति विभाषा इति च न सम्बध्यते, अनयोः सम्बन्धः अत्र नास्ति। अतः अवतनोति इति अवतानः इत्यस्ति, एवं खलु। अतः अणप्रत्ययपरतः अव उपसर्गपूर्वकात् तनधातोः तत्र अणप्रत्ययपरतः उपधः वृद्धौ च सत्याम् अवतानः इति रूपं सिद्धं भवति, एवं खलु। अपि च ज्वालः ज्वलः चालः चलः इत्यादिषु ज्वलः चलः इत्यादिषु तत्र पचा नाम अच् पचादिगण पाठे सामर्थ्यात् वक्तव्यः। नाम नन्दिग्रही पचादिभ्यो लुणिन्यच इत्यनेन इति भावः। व्याख्याता कथयति अवतान इत्येव भाष्ये उदाहरणमिति भावः इति। सम्यक्। इति एतावान् विशेषः ज्वलिति कसन्देभ्योऽणः इत्यत्र भवति। अत्र अन्येपि ये धातवः अस्माभिः पठिताः तेषु सर्वत्र द्रष्टव्यं। जलघातने इत्यस्ति, जालः जलः, टल इत्यस्ति, टालः टलः, ष्ठल इति अस्ति, स्थलः स्थालः, हल अस्ति, हालः हलः, णल णालः णलः, एवं पतल् पातः पतः, शल् एवं खलु। शः साहः सहः, रमु क्रीडायां रामः रमः रमते इति रामः, शद्ल इत्यपि अस्ति, सादः सदः, एवमेव अन्ये अपि भवन्ति ये धातवः ते सर्वेपि अत्र ज्ञेयाः। नाम ज्वलिति कसन्तेषु ये धातवः ते इति एतत् सूत्रगतः कश्चन विशेषः। इदानीम् अग्रिमं सूत्रं पश्यामः। व्याख्याता कथयति स्याद्व्यतः सृ तावदेव कथयति। तत्र सूत्रं समग्रं मूले पठामः। स्याद्व्यतः सृसंस्रवतीर्ण वसावह्रिलिः श्लिषश्वसश्च इति। स्याद्व्यतः सृसंस्रवतीर्ण वसावह्रिलिः श्लिषश्वसः इति पञ्चमी विभक्तेः बहुवचनान्तं द्वन्द्वपदं भवति, समाहारद्वन्द्वयुक्तं पदं भवति। व्याख्याता कथयति स्या आत् व्यधः आसृ संसृ अतीर्ण अवसा अवहृ लिह श्लिष श्वस् येषाम् एकादशानां समाहारद्वन्द्वात् पञ्चमी इत्युच्यते। समाहारद्वन्द्वात् प्रकृते पञ्चमी भवति इति भावः। अनुपसर्गादिति निवृत्तम् उत्तरसूत्रे अनुपसर्गग्रहणात्। इतः अग्रिमसूत्रे अन्यथा अनुपसर्गात् दुन्योरनुपसर्ग इत्यत्र अनुपसर्गग्रहणं न कुर्यात्। अतः तत्र पुनः अनुपसर्गग्रहणं प्रकृतसूत्रे अनुपसर्गात् इत्येतस्य निवृत्तिं ज्ञापयति इति भावः। अस्तु, एवञ्च तत्सम्बद्धं विभाषाग्रहणं च नानुवर्तते। अतः तत्सम्बद्धं विभाषाग्रहणमपि अत्र नानुवर्तते। दाः नित्यम् इति मूले द्रष्टव्यम्। श्यैं प्रभृतिभ्यः नित्यं णः स्यात्। सूत्रे श्यैं प्रभृतयः ये धातवः परिगणिताः श्यै इति व्यधः स्याद्व्यधः सृ सम् उपसर्गपूर्वक पुनः सृ संसृ अतिपूर्वक इण अतीण अवपूर्वक शः अवसावहृ
अवसौ अवस अवस अवहृ अव उपसर्ग हृ ततः लिह श्लिष श्वस एतेभ्यः कर्तरि णः प्रत्ययः नित्यं भवति इति बहवः विकल्पादिकं नास्ति इति भावः। सम्यक्। तत्र व्याख्याता कथयति शैङ् इति मूले श्यैङः अवस्यतेश्च अदन्तत्वात् सिद्धे पृथग्ग्रहणम् उपसर्गे कं बाधितुम् इति भावः। व्याख्याता कथयति शैङ् धातोः अवपूर्वकस्य शो धातोश्च मूले अस्ति खलु श्या अर्थात् शैङ् इति भावः। अवपूर्वकपूर्वात् शो अर्थात् अवसा इति मूले सूत्रे दृश्यते खलु। धातोश्च कृतात्वयोः सूत्रे निर्देशः तयोः आदन्तत्वादेव सिद्धे पुनर्ग्रहणम् आतश्चोपसर्गे इति कप्रत्ययबाधनार्थमित्यर्थः। उपसर्गे सत्यपि प्रकृते कप्रत्ययः न भवति णप्रत्यय एव भवति इति एतदर्थः इति भावः। अतः उदाह्रियते अवश्यायः प्रतिश्यायः इति। अव उपसर्गपूर्वक श्यैङ् इति धातोः णप्रत्ययः कर्तृर्थे। तत्र आदे च उपदेशेषु इत्यनेन ऐकारस्य स्थाने आकारः अवश्या ण तस्य अ अवशिष्यते। तद् व्याख्याता कथयन्नस्ति श्यैङः आत्वे कृते नाम तत्र तदेव आदे च उपदेशेषु इति णः आतो युक् नाम आतो युक् कृतोः आतो युक् कृति आतो युक् कृतोः इत्यनेन सूत्रेण युगागमः भवति। अतः प्रतिश्याय प्रतिश्याय विभक्तिकार्यकृते सति प्रतिश्यायः इति भवति। क्षन्तव्यः अवश्यायः इति भवति। प्रति उपसर्गपूर्वकतया इत्थमेव सिद्धिः प्रतिश्यायः इति च भवति। कफादिजन्यः विकारविशेषः प्रतिश्यायः इत्युच्यते। एवं खलु। ततः अग्रे कथयति स्याद्व्यधासृ इति अस्ति खलु। श्याश्च आच्च श्या एतदनन्तरं सूत्रे अस्ति आत् श्या आत्। अतः मूले तत्र कथयति आत् इति नाम उदाहरणं वक्ष्यते इति शेषः। तद् व्याख्याता कथयति आदन्तस्योदाहरणसूचनं नाम सूत्रे आत् इति यः श्यैङ् इति धातोः अनन्तरं विषयः उक्तः वर्तते तत्सम्बद्धानि उदाहरणानि अधुनोच्यन्ते इति भावः। तत्र उदाह्रियते दायः धायः व्याधः नैव दायः धायः एतदुदाहरणद्वयम् अत्र दत्तं वर्तते। सम्यक्। तत्र णे आतो युक् इति कथयति। ददाति इति दायः दधाति इति धायः दाधातोः स्यादधासृसंस्रवतेन वसावह्रिलिः श्लिश्वसश्चित्यनेन सूत्रेण प्रत्ययः तस्य अ अवशिष्यते। दा अ आतो युक् कृतोः इत्यनेन सूत्रेण युगागमः भवति। दा य अ दाया विभक्तिकार्ये कृते दायः इति सिद्ध्यति इति भावः। दायः दायौ दायाः एवमेव धायः लुधाय धारणपोषणयोः अत्र समानैव प्रक्रिया। प्रत्ययः भवति स अ अवशिष्यते आतो युक् कृतोः इत्यनेन युगागमः भवति दायः इति सिद्ध्यति। एवं खलु। स्याद् व्यधः इदानीं व्यधधातुः अस्ति सूत्रे अग्रे। तत्र कथयति व्याधः व्याख्याता कथयति व्यधेरणे उपधा वृद्धिः। व्यध इति उपसर्गपूर्वकात् णप्रत्ययः उपधा वृद्धिश्च भवति। केन अतो उपधायाः यतः णित् णकारः परतः णित् णप्रत्ययः परतः अस्ति अतः व्याधः इति रूपं सिद्धं भवति। णप्रत्ययः तु स्याद्व्यधः इत्यादि सूत्रेण एव इति भावः। सम्यक्। ततः अग्रे भवति सृ धातुः
तस्य सृगतौ आङ् पूर्वः सम्पूर्वश्च मूले उक्तं खलु व्यधासृ संसृ इति तत्र सूत्रे एव आङ् पूर्वकतया सृधातुः पठितः वर्तते पुनः समुपसर्गपूर्वकतया अपि पठितः वर्तते आसृ व्यध आसृ संसृ एवं रीत्या अतः आङ् पूर्वकस्य आस्रावः इति उदाहरणमस्ति सम् उपसर्गपूर्वकस्य संस्रावः इति च उदाहरणं दत्तम् अस्ति तत्र आङ् उपसर्गपूर्वकतया सृधातोः णप्रत्ययः भवति अचुन्यणिति इत्यनेन वृद्धिः अजन्तस्य अङ्गस्य अतः आस्रौ अ आवादेशः आस्राव अ आस्रावः एवं सम् उपसर्गपूर्वात् संसृ अ संस्रावः इति च उदाहरणं भवति इति भावः सम्यक् अत्यायः इदानीं संस्र अतीण् नाम अति उपसर्गपूर्वक इणगतौ इति धातुः वर्तते सूत्रे इति भावः अतः अति इ ण धातोः वृद्धिः अति ऐ अ आयादेशः अति आय अ पुनः अति आय इत्यत्र यणसन्धिः अत्यायः इति प्रयोगः भवति अतिक्रमणं करोति यः सः अत्यायः इति भवति ततः वस अवतीर्ण एवं खलु अवतीर्ण वस वसव अवसव मूले पश्यामः चेत् अवसायः तर्हि अवतीर्ण इति इणधातुः णकारान्तत्वेनैव गृहीतः अग्रे अवस अवस अवतीर्ण अवस एवं खलु अथवा अव उपसर्गपूर्वकतया प्रकृते शो अन्तकर्मणि इति धातुः स्वीकृतः वर्तते इति भावः अवसा इति इत्यत्र सूत्रे अवसा इति अस्ति खलु तत्र अयं धातुः वर्तते इति भावः धात्वादेशः स इत्यनेन तस्य षत्वं भवति अवसो इति भवति आदेश उपदेश इत्यनेन आत्वं भवति अवसा इत्यवस्थायां न प्रत्यये सति आतो युग्नन् कृतोः इत्यनेन युगागमे च सति अवसाय अवसाय विभक्तिकार्ये कृते सति अवसायः इति रूपं सिद्धं भवति अवहृ अव उपसर्गपूर्वकः हृ धातुः अपि अस्ति तत्र अवहृ इत्यस्मात् णप्रत्यये परतः अवहृण धातोः वृद्धिः नाम अचुन्यणि इत्यनेन अवहार अवहार विभक्तिकार्ये कृते सति अवहारः इति च रूपमत्र सिद्धं भवति अग्रे सूत्रे धातुः दृश्यते लिह तस्य मूले उदाहरणं दत्तमस्ति लेहः व्याख्याता किं कथयति अत्याय इत्यत्र किम् उक्तवान् आस्रावः संस्रावः इति तु उक्तवान् खलु अचुन्निति वृद्धिः आवादेशः अग्रे किं कथयति अत्याय इति अतिपूर्वात् इणधातोर्णे वृद्ध्या यावादेशौ अवसाय अवपूर्वात् शो अन्तःकर्मणि इत्यस्मात् ऋणे आत्व्यातो युक् लेहः श्लेष इति उदाहरणद्वयं युगपत् कथयति ऋणे लघुपतगुणः लेढि इति लेहः लिह इति सूत्र इति धातोः णप्रत्यये सति लघुपतगुणे च सति लेह लेह विभक्तिकार्ये कृते सति लेहः इति भवति श्लिष्णाति इति श्लेषः एवं खलु श्लिष धातुः भवति श्लिष आलिङ्गने इति ततः श्लिष धातोः तत्र णप्रत्यये सति लघुपतगुणे च सति श्लेष विभक्तिकार्ये कृते सति श्लेषः इति सिद्धं भवति अन्ते अस्ति श्वस श्वसप्राणने इति धातुः तस्मात् णप्रत्यये सति उपधः वृद्धौ च सति श्वास इति शब्दः सिद्धः भवति तदेव व्याख्यातः कथयति श्वास इति णे उपधः वृद्धिः श्वासः इति प्रयोगः सिद्धः भवति इति भावः इति एतावान् विशेषः अस्मिन् सूत्रे भवति क्रमशः अस्माभिः उदाहरणानि अत्र सर्वाण्यपि इमानि दृष्टानि अग्रिमं सूत्रमादाय
अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यवणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अयं चतुर्थः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।